ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंघाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः षष्प्याय च फेन्याय च नमः शिखर्याय च प्रभाक्ष्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंसलाय च क्षजनाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठ्याय च वृक्ष्याय च नमः स्थल्प्याय च गेक्ष्याय च नमः कात्याय च गह्वरेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊर्म्याय च शूर्म्याय च नमः पन्याय च पन्नषड्ढ्याय च नमः पगुरमानाय च भिघ्नते च नमः आख्यतते च प्रख्यतते च नमः वह्किरिकेभ्यो देवानागो हृदयेभ्यो नमः विक्षेरकेभ्यो नमः विचिन्वत्केभ्यो नमः निरहतेभ्यो नमः विवत्केभ्यः द्रापेन्धसस्पते दरिद्रन्नीललोहितः येषां पुरुषाणामेषां पशूनां माभेर्मारो मोयेषां किञ्चनाममतो याते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तजानां डचीयसे इमागं रुद्राय तपसे कवर्तिरे क्षजद्वीराज प्रभरामहे मतमु यथा नः समसद्विपदे चतुष्पथे विश्वं पृष्ठं ग्रामे अस्मिन्ननातरो मृडाना रुद्रातनामयस्कृदक्षयद्वीराज नमसा विदेमते यच्छञ्चयोश्च मनुरा यजे पिता ततश्यामतमरुद्रप्रणीतौ मानो महान्तमतमानोद्भकौ मानवुक्षन्तमतमानवुक्षितौ मानावतेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयोषि मानो घोषु मानो स्वेषु रीरिषः वीरान्मानो रुद्रभामितो विधीरविष्मन्तो नमसा विदेमते आरात्ते घोग्नवतपोरुषग्ने क्षयद्वीराज सुम्नमस्मेते अस्तु रक्षा च नोध च देवप्रो क्षता च नस्तन्मयच्चत्विपर्वा स्तुहि श्रुतं गत्तशतं इवानं मृगन्न भीमः उपहत्वमुग्रौ मृडा च नित्रे रुद्रस्तमानो अन्यन्ते अस्मिन्नवपन्तु सेना फलना रुद्रस्य हेतनवर्णत्वपरित्वेषस्य धर्मतरगायोः अवस्थिरामघवत्वस्तनष्ट्वमेट्वस्तोकाय तनजाय मृडजः मेडुष्टभशिवतभशिवानस्सुमना भव परमे वृक्षाय धन्यधाय कृत्यं वसाना च रपनाकौ बिभ्रदागहि विकिरत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रं हेतजोन्यमस्मिन् निवपन्तु ताः सहस्राणि सहस्रधा बाहुवो स्तवहेतयः तासामीशानो भगवः पराचीना मुखाकृतिः सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्वसि नमोर्द्रेभ्योऽस्मिन् महच्चन्नवेऽन्तरिक्षे भवाति नीलग्रीवास्य दिगन्धाः सर्वाधक्षमाचराः नीलग्रीवास्य दिगन्धादिवगन् रुद्रा उपस्तृताः ये वृक्षे सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकासक्कपर्धिनः
येन्नेषु विविच्यन्ति पात्रेषु पुतो जनानु ये पथां पत्रक्षैलप्रदायुप्युतः तेषाकं सहस्रयोजने वधन्वानि तन्वसि नमोर्द्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वृषभशभस्तेभ्यो 10 प्राचेर्दश दक्षिण 10 प्रतीचेर्दशोऽतीचेर्दशोत्वास्तेभ्यो नमस्ते नामर्यन्त्वेजन् विश्वश्च नात्वेष्टि तं वोचं भेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवेबन्धनान् मत्योर्मक्षीयमामृतातु यो रुद्र अग्नो योऽप्सु यवोषधीषु यो रुद्रा विश्वा भवनाविवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतं पाशामृत्योर्मत्याय हन्तवे तान् यज्ञस्य माजजा सर्वान् वयजामहे मृच्यवे स्वाहा मृच्यवे स्वाहा प्राणानां ग्रन्थरशरुद्रमाविशान्तकः तेनाह्नेनाप्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवम् ओम शांति शांति शांति।